ॐ श्री परमात्मने नमः। अथ त्रिंशोऽध्यायः। अथातोऽर्थे दशमहामूलीयम् अध्यायं व्याख्यास्यामः इति ह स्माह भगवान् अत्रेयः। अर्थे दशमहामूला समासक्ता महाफलाः महच्चार्थश्च हृदयं पर्यायैरुच्यते बुधैः षडङ्गम् अङ्गं विज्ञानम् इन्द्रियाण्यर्थपञ्चकम् आत्मा च सगुणश्चेतश्चिन्त्यं च हृदि संश्रितम् प्रतिष्ठार्थं हि भावानाम् येषां हृदयमिष्यते गोपानसीनामागारकर्णिकेवार्थचिन्तकै तस्योपघातान्मूर्छायं वेदान्मरणमृच्छति यद्धि तत्स्पर्शविज्ञानं दारितत्तत्र संश्रितं तत्परस्योजसः स्थानं तत्र चैतन्यसंग्रहः हृदयं महदर्थश्च तस्मात् उक्तं चिकित्सकै तेन मूलेन महता महामूलामता दश ओजो वः शरीरेऽस्मिन् विधम्यन्ते समन्ततः येनोजसा वर्तयन्ति प्रीणिताः सर्वदेहिनः यद्रेते सर्वभूतानां जीवितं नावतिष्ठते यत्सारमादौ गर्भस्य यत्तद्गर्भरसाद्रसः संवर्तमानं हृदयं समाविशति यत्पुरा यस्य नाशात्तु नाशोऽस्ति धारि यद्हृदयाश्रितं यच्छरीररसस्नेह प्राणा यत्र प्रतिष्ठिताः तत्फला बहुधा वाता फलन्तीव महाफलाः ध्मानाद्धमन्यः श्रवणात् श्रोतांसि शरणात् शिराः तन्महत्या महामूलास्तच्चोजःपरिरक्षता परिहार्य विशेषेण मनसो दुःखहेतवः हृद्यं यत् स्यात् यदौजस्यं श्रोतसां यत्प्रसादनं तत्सेव्यं प्रयत्नेन प्रशमो ज्ञानमेव च अथ खलु एकं प्राणवर्धनानाम् उत्कृष्टतमम् एकं बलवर्धनानाम् एकं ब्रह्मणानाम् एकं नन्दनानाम् एकं हर्षणानाम् एकम् अयनानाम् इति तत्र अहिंसा प्राणिनां प्राणवर्धनानाम् उत्कृष्टतमम् वीर्यं बलवर्धनानां विद्या ब्रह्मणानाम् इन्द्रियजयो नन्दनानां तत्त्वावबोधो हर्षणानां ब्रह्मचर्यमयनानाम् इति एवम् आयुर्वेदविदो मन्यन्ते तत्र आयुर्वेदविदः तन्त्रस्थानाध्यायप्रश्नानां पृथक्त्वेन वाक्यशो वाक्यार्थशोऽर्थावयवश्च प्रवक्तारो मन्तव्याः तत्राह कथं तन्त्रादीनि वाक्यशो वाक्यार्थशोऽर्थावयवश्चोक्तानि भवन्तीति अत्रोच्यते तन्त्रम् आर्षं कार्ष्ण्येन यथाम्नायम्
उच्यमानं वाक्यशो भवति उक्तम्। बुद्ध्या सम्यक् अनुप्रविश्य अर्थतत्त्वं वाग्भिः व्यास समास प्रतिज्ञा हेतुदाहरणोपनय निगमन युक्ताभिः त्रिविध शिष्य बुद्धिगम्याभिः उच्यमानं वाक्यार्थशो भवति उक्तम्। तंत्र नियतानाम् अर्थदुर्गाणां पुनः विभावनैः उक्तम् अर्थावयवशः भवति उक्तम्। तत्र चेत् प्रष्टारः स्युः चतुर्णां ऋक्सामयजुरथर्ववेदानां कं वेदम् उपदिशन्ति आयुर्वेदविदः। किम् आयुः कस्मात् आयुर्वेदः किमर्थम् आयुर्वेदः शाश्वतः अशाश्वतो वा कति कानि च अस्य अंगानि कैश्च अयम् अध्येतव्यः किमर्थं च इति। तत्र भिषजा प्रश्नेनैवं चतुर्णां ऋक्सामयजुरथर्ववेदानाम् आत्मनः अथर्ववेदे भक्तिः आदेश्या। वेदो हि आथर्वणो दान स्वस्त्ययन बलिमंगल होम नियम प्रायश्चित्तोपवास मंत्रादि परिग्रहात् चिकित्सां प्राह। चिकित्सा च आयुषः हितायोपदिश्यते। वेदं च उपदिश्य आयुः वाच्यम्। तत्र आयुः चेतनानुवृत्तिः जीवितम् अनुबन्धः धारि च इति एकः अर्थः। तदा आयुर्वेदयतीति आयुर्वेदः कथमिति चेत् उच्यते स्वलक्षणतः सुखासुखतो हिताहिततः प्रमाणाप्रमाणतश्च। यतश्च आयुष्याणि अनायुष्याणि च द्रव्यगुणकर्माणि वेदयति अतोऽपि आयुर्वेदः। तत्र आयुष्याणि अनायुष्याणि च द्रव्यगुणकर्माणि केवलेनोपदेक्ष्यन्ते तन्त्रेण। तत्र आयुः उक्तं स्वलक्षणतः यथावत् इहैव पूर्वाध्याये च। तत्र शारीर मानसाभ्यां रोगाभ्याम् अनभिद्रुतस्य विशेषेण यौवनवतः समर्थानुगत बलवीर्ययशः पौरुषपराक्रमस्य ज्ञानविज्ञानेन्द्रियेन्द्रियार्थ बलसमुदये वर्तमानस्य परमर्धी रुचिर विविधोपभोगस्य समृद्ध सर्वारंभस्य यथेष्टविचारिणः सुखम् आयुः उच्यते। असुखम् अतः विपर्ययेण हितैषिणः पुनर्भूतानां परस्वादुपरतस्य सत्यवादिनः समपरस्य परीक्षकारिणो प्रमत्तस्य त्रिवर्गं परस्परेणानुपहतम् उपसेवमानस्य पूजार्ह संपूजकस्य ज्ञानविज्ञानोपशमशीलस्य वृद्धोपसेविनः सुनियतरागरोषेर्ष्यामदमानवेगस्य सततं विविधप्रदानपरस्य तपोज्ञानप्रशमनित्यस्याध्यात्मवेदस्तत्परस्य लोकम् इमं च अमुं च अवेक्षमाणस्य स्मृतिमतिमतो हितम् आयुः उच्यते। अहितम् अतः विपर्ययेण। प्रमाणम् आयुषस्त्वर्थेन्द्रिय मनोबुद्धि चेष्टादीनां व्यकृति लक्षणैरुपलभ्यते निमित्तैः। अयम् अस्मात् क्षणात् मुहूर्तात् दिवसात् त्रिपञ्चसप्तदशद्वादशात् पक्षान् मासात् षण्मासात् संवत्सराद्वा स्वभावम् आपत्स्यते इति। तत्र स्वभावः
प्रवृत्तेरुपरमो मरणम् अनित्यता निरोध इत्येकोऽर्थः इत्यायुषः प्रमाणम् अतो विपरीतम् अप्रमाणम् अरिष्टाधिकारे देह प्रकृति लक्षणम् अधिकृत्य चोपदिष्टम् आयुषः प्रमाणम् आयुर्वेदे प्रयोजनं चास्य स्वस्थस्य स्वास्थ्य रक्षणम् आतुरस्य विकार प्रशमनं च सोऽयम् आयुर्वेदः शाश्वतो निर्दिश्यते अनादित्वात् स्वभाव संसिद्ध लक्षणत्वात् भाव स्वभाव नित्यत्वाच्च न हि नाभूत् कदाचित् आयुषः संतानो बुद्धि संतानो वा शाश्वतश्चायुषो वेदिता अनादि च सुख दुःखं सद्रव्य हेतु लक्षणम् अपरापरयोगात् एष च अर्थ संग्रहो विभाव्यते आयुर्वेद लक्षणम् इति गुरु लघु शीतोष्ण स्निग्ध रूक्षादीनां द्रव्याणां सामान्य विशेषाभ्यां वृद्धि ह्रासो यथोक्तं गुरुभिः अभ्यस्यमानैः गुरुणाम् उपचयो भवति अपचयो लघूनाम् एवमेव इतरेषाम् इति एष भाव स्वभावो नित्यः स्वलक्षणं च द्रव्याणां पृथिव्यादीनां सन्ति तु द्रव्याणि गुणाश्च नित्यानित्याः न हि आयुर्वेदस्य अभूत्वोत्पत्तिरुपलभ्यते अन्यत्रावबोधोपदेशाभ्याम् एतद्वै द्वयम् अधिकृत्योत्पत्तिम् उपदिशन्ति एके स्वाभाविकं च अस्य लक्षणम् अकृतकम् यदुक्तम् इहाद्येऽध्याये च यथा अग्नेः औष्ण्यम् अपां द्रवत्वम् भावस्वभाव नित्यत्वम् अपि चास्य यथोक्तम् गुरुभिरभ्यस्यमानैः गुरूणाम् उपचयो भवति अपचयो लघूनाम् इति तस्य आयुर्वेदस्य अंगानि अष्टौ तद्यथा कायचिकित्सा शालाक्यं शल्यापहर्तृकं विषगरवैरोधिकप्रशमनं भूतविद्या कौमारभृत्यकं रसायनं वाजीकरणम् इति स च अध्येतव्यो ब्राह्मणराजन्यवैश्यैः तत्र अनुग्रहार्थं प्राणिनां ब्राह्मणैः आरक्षार्थं राजन्यैः भृत्यर्थं वैश्यैः सामान्यतो वा धर्मार्थकामपरिग्रहार्थं सर्वैः तत्र यत् अध्यात्मविदां धर्मपथस्थानां धर्मप्रकाशकानां वा मात्रे पित्रे भात्रे बन्धु गुरुजनस्य वा विकारप्रशमने प्रयत्नवान् भवति यच्चायुर्वेदोक्तम् अध्यात्मम् अनुध्यायति वेदयति अनुविधीयते वा सः अस्य परो धर्मः या पुनः ईश्वराणां वसुमतां वा सकाशात् सुखोपहार निमित्ता भवति अर्थावाप्तिरारक्षणं च या च स्वपरिगृहीतानां प्राणिनाम् आतुर्यात् आरक्षा सोऽस्यार्थः यत् पुनरस्य विद्वद्ग्रहणयशः शरण्यत्वं च या च सम्मानशुश्रूषा यच्चेष्टानां विषयाणाम् आरोग्यम् आधत्ते सोऽस्य कामः इति यथा प्रश्नम् उक्तम् अशेषेण अथ भिषग् आदितः एव भिषजा प्रष्टव्यः अष्टविधं भवति तन्त्रं
तंत्रार्थान् स्थानं स्थानार्थान् अध्यायम् अध्यायार्थान् प्रश्नं प्रश्नार्थांश्चेति प्रेष्टेन च एतद् वक्तव्यम् अशेषेण वाक्यशः वाक्यार्थशः अर्थावयवसश्चेति। तत्र आयुर्वेदः शाखा विद्या सूत्रं ज्ञानं शास्त्रं लक्षणं तंत्रम् इति अनर्थान्तरम्। तंत्रार्थः पुनः स्वलक्षणैः उपदिष्टः स च अर्थः प्रकरणैः विभाव्यमानो भूय एव शरीरवृत्तिहेतु व्याधिकर्म कार्य काल कर्तृकरण विधि विनिश्चयात् दश प्रकरणः। तानि च प्रकरणानि केवलेनोपदेक्ष्यन्ते तंत्रेण। तंत्रस्य अष्टौ स्थानानि तद्यथा श्लोक निदान विमान शारीरेन्द्रिय चिकित्सित कल्प सिद्धि स्थानानि। तत्र 30 अध्यायकं श्लोकस्थानम् अष्टाष्टाध्यायकानि निदान विमान शारीरस्थानानि 12 इन्द्रियाणां 30 चिकित्सितानां 12 कल्पसिद्धिस्थाने भवतः। भवति चात्र 32 12 च त्रीण्यष्टकान्येषु समाप्तिरुक्ता श्लोकौषधारिष्टविकल्पसिद्धि निदानमानाश्रयसंज्ञकेषु स्वे स्वे स्थाने यथास्वं च स्थानार्थ उपदेक्ष्यते। स 20 अध्यायशतं शृणु नाम क्रमागतम्। दीर्घञ्जीवोऽप्यपामार्गतण्डुलारग्वधादिको षड्विरेकाश्रयश्चेति चतुष्को भेषजाश्रयः मात्रा तस्याशितीयौ च न वेगान्धारणं तथा इन्द्रियोपक्रमश्चेति 4 स्वास्थ्यवृत्तिकाः खुड्डाकश्च चतुष्पादो महास्तिश्रेषणस्तथा सहवातकलाख्याने विद्यान्निर्देशिकान् बुधः स्नेहनस्वेदनाध्याया वूभौ यश्चोपकल्पनः चिकित्सा प्राभृतश्चैव सर्व एव प्रकल्पनाः कियन्तः शिरसि यश्च त्रिशोफाष्टोदरादिको रोगाध्यायो महांश्चैव रोगाध्याय चतुष्टयम् अष्टौ निन्दितसङ्ख्यातस्तथा लङ्घनतर्पणे विधिशोणितिकश्चैव व्याख्यातास्तत्र योजनाः। यज्जः पुरुषसङ्ख्यातो भद्रकाप्यान्नपानिको विविधाशितपीति यश्चत्वारोन्न विनिश्चया 10 प्राणायतनिकस्तथार्थे 10 मूलिकः द्वावेतौ प्राणदेहार्थौ प्रोक्तौ वेद्यगुणाश्रयो औषधस्वस्थनिर्देश कल्पनारोगयोजना चतुष्का षट्क्रमेणोक्ता सप्तमश्चान्नपानिकः 2 चान्त्यो संग्रहाध्याया वितित्रिंशकमर्थवत् श्लोकस्थानं समुद्दिष्टं तन्त्रस्यास्य शिरः शुभम् चतुष्काणां महार्थानां स्थानेऽस्मिन् संग्रहः कृतः श्लोकार्थः संग्रहार्थश्च श्लोकस्थानम् अतः स्मृतम् ज्वराणां रक्तपित्तस्य गुल्मानां मेहकुष्ठयोः शोषोन्मादनिदाने च
स्यात् अपस्मारिणां च यत् इत्यध्यायाष्टकमिदं निदानस्थानमुच्यते रसेषु त्रिविधे कुक्षौ द्वंसे जनपदस्य च त्रिविधे रोगविज्ञाने श्रोतः स्वपै च वर्तने रोगानीके व्याधिरूपे रोगाणां च विषज्जिते अष्टौ विमानान्युक्तानि मानार्थानि महर्षिणा कतिधा पुरुषीयं च गोत्रेणातुल्यमेव च खुड्डिका महती चैव गर्भावक्रान्तिरुच्यते पुरुषस्य शरीरस्य विचयौ द्वौ विनिश्चितौ शरीरसङ्ख्यासूत्रं च जातेरष्टममुच्यते इत्युद्दिष्टानि मुनिना शारीराण्यत्रिषु नुना वर्णस्वरीयः पुष्पाख्यस्तृतीयः परमर्षिणः वर्णस्वरीयः पुष्पाख्यस्तृतीयः परिमर्शनः चतुर्थ इन्द्रियानीकः पञ्चमः पूर्वरूपिकः कतमानि शरीरीयः पन्नरूपोऽप्यवाक्षिराः यस्य श्यावनिमित्तश्च सद्यो मरण एव च अणुज्योतिरिति ख्यातस्तथा गोमयचूर्णवान् द्वादशाध्यायकं स्थानम् इन्द्रियाणाम् इति स्मृतम् अभयामलकीयं च प्राणकामीयमेव च करप्रचितकं वेद समुत्थानं रसायनं संयोगक्षरमूलीय मासिक्तक्षीरकं तथा माषपर्णप्रतीयं च पुमाञ्जातबलादिकम् चतुष्कद्वयमप्येतद् अध्यायद्वयमुच्यते रसायनमिति ज्ञेयं वाजीकरणमेव च ज्वराणां रक्तपित्तस्य गुल्मानां मेहकुष्ठयोः शोषोन्मादेऽप्यपस्मारे क्षतसोथोदरार्शशाम् ग्रहणी पाण्डुरोगाणां श्वासकासातिसारिणां छर्दि विसर्पतृष्णानां विषमद्यविकारयोः द्विव्रणीयं त्रिमर्मीयम् उरुस्तम्भिकमेव च वातरोगे वातरक्ते योनिव्यापत्सु चैव यत् त्रिंशच्चिकित्सितान् युक्तान् यतः कल्पान् प्रचक्ष्महे फलजीमूतकेष्वाकु कल्पोऽधमार्गवस्य च पञ्चमो वत्सकस्योक्तः षष्ठश्च कृतवेदने श्यामात्रिवृत्तयो कल्पस्तथैव चतुरङ्गुले तिल्वकस्य सुधायाश्च सप्तलासङ्खिनीषु च दन्तीद्रवन्त्यो कल्पश्च द्वादशोऽयं समाप्यते कल्पना पञ्चकर्माख्या बस्तिसूत्री तथैव च स्नेहव्यापदिकी सिद्धिर्नेत्रव्यापदिकी तथा सिद्धिः शोधनयोश्चैव बस्तिसिद्धिस्तथैव च प्राश्रेति मर्मसङ्ख्याता सिद्धिर्बस्त्याश्रया च या फलमात्रा तथा सिद्धिः सिद्धिश्चोत्तरसंज्ञिता सिद्धयो द्वादशैवेतास्तन्त्रं चासु समाप्यते स्वे स्वे स्थाने तथाध्याये चाध्यायार्थः प्रवक्ष्यते
तं ब्रूयात् सर्वतः सर्वं यथा स्वं व्यर्थसङ्ग्रहात् प्रेच्छात् तन्त्राद्यथाम्नायं विधिना प्रश्न उच्यते प्रश्नार्थो युक्तिमांस्तस्य तन्त्रेणैवार्थनिश्चयः निरुक्तं तन्त्रणात् तन्त्रं स्थानम् अर्थप्रतिष्ठया अधिकृत्यार्थमध्याय नाम संज्ञा प्रतिष्ठिता इति सर्वं यथा प्रश्नम् अष्टकं सम्प्रकाशितं कार्ष्णेन चोक्तस्तन्त्रस्य संग्रहः सुविनिश्चितः सन्ति पालविकोत्पाताः संक्षोभं जनयन्ति ये वर्तकानाम् इवोत्पाताः सहस्रैवाविभाविताः तस्मात् तान् पूर्वसञ्जल्पे सर्वताष्टकमादिशेत् परावरपरीक्षार्थं तन्त्रशास्त्रविदां बलम् शब्दमात्रेण तन्त्रस्य केवलस्यैकदेशिकाः भ्रमन्त्यल्पबलास्तन्त्रे जाशब्देनेव वर्तकाः पशुः पशूनां दौर्बल्यात् कश्चिन्मध्ये व्रेकायते स सत्यं व्रेकमासाद्य प्रकृतिं भजते पशुः तद्वद् अग्नोग्नमध्यश्च कश्चिन्मोखर्यसाधनः स्थापयत्याप्तम् आत्मानम् आप्तं त्वासाद्य भिद्यते बभ्रुर्गूढ इवोर्णाभिरबुद्धिरबहुश्रुतः किं वै वक्ष्यति सञ्जल्पे कुण्डभेदी जडो यथा सद्वृत्तेर्न विगृह्णीयात् भिषग् अल्पश्रुतैरपि हन्यात् प्रश्नाष्टकेनादावितरांस्त्वाप्तमानिनः दम्भिनो मुखरो यज्ञ प्रभूता बद्धभाषिणः प्रायः प्रायेण सुमुखा सन्तो युक्ताल्पभाषिणः तत्त्वज्ञानप्रकाशार्थम् अहङ्कारमनाश्रितः स्वल्पाधाराग्नमुखरान् मर्शयन्न विवादिनः परो भूतेष्वनुक्रोशस्तत्त्वज्ञाने परादया येषां तेषाम् असद्वाद निग्रहे निरता मतिः असत्पक्षाक्षणित्वार्थी दम्भपारुष्यसाधनाः भवन्त्यनाप्ता स्वेतन्त्रे प्रायः परविकथकाः तान् कालपाशसदृशान् वर्जयेच्छास्त्रदूषकान् प्रशमज्ञानविज्ञानपूर्ण सेव्याभिषक्तमाः समग्रं दुःखमायत्तम् अविज्ञाने द्वयाश्रयं सुखं समग्रं विज्ञाने विमले च प्रतिष्ठितम् इदमेवमुदारार्थम् अज्ञानं न प्रकाशकं शास्त्रदृष्टि प्रणष्टानां यथैवादित्यमण्डलम् तत्र श्लोकाः अर्थे दशमहामूला संज्ञा चाशां यथा कृताः अयत्नान्ता षडग्र्याश्च रूपं वेदविदां च यत् सप्तकश्चाष्टकश्चैव परिप्रश्नः सनिर्णया यथा वाच्यं यदर्थं च षड्विधाश्चैकदेशिकाः अर्थे दशमहामूले सर्वम् एतत् प्रकाशितं संग्रहश्चायमध्यायस्
तन्त्रस्यैव केवलः यथा सुमनसां सूत्रं संग्रहार्थं विधीयते संग्रहार्थं तथार्थानां ऋषिणा संग्रह कृतः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अर्थे दशमहामूलीयो नाम त्रिंशोऽध्यायः। अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते इयताविधिना सर्वं सूत्रस्थानं समाप्यते इति श्रीधन्वन्तरिरर्पणमस्तु।